तत्परं वत्सस्वभावसंयुक्तं वेदशास्त्रार्थकोविदं नानाश्रीपुरुषशिष्यैः वन्दितं सर्वपूजितं गीताप्रबोधशार्दूलं नानावृतभूषितं सौराष्ट्रभाषया दिव्यं गीताशास्त्रकरं कविं तामसादिगुणैहीनं सदाचारप्रवर्तकं सर्वसद्गुणसम्पन्नं पद्मनाभं विभावये। हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्याद्रव्यं त्वमेव, त्वमेव सर्वं मम देव देव। अथ आत्मसंयमयोगो नाम षष्ठोऽध्यायः। श्रीभगवानुवाच अनाश्रितकर्मफलं कार्यं कर्म करोति यः स सन्न्यासी स योगी च न निरग्निर्न चाक्रियः। यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव, न ह्यसन्न्यस्तसङ्ग्रहः योगी भवति कश्चन। आरुरुचोरुणे योगं कर्म कारणमुच्यते, योगारूढस्य तस्यैव समः कारणमुच्यते। यदा विनेन्द्रियार्थेषु न कर्मस्वनुसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते। उद्धरेदात्मनात्मानं आत्मानम् अवसादयेत्, आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः। बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः, अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्। जितात्मनः प्रशान्तस्य परमात्मा समाहितः, शीतोष्णसुखदुःखेषु तथा मानापमानयोः। ज्ञानविज्ञानतृप्तात्मा भूगस्थो विजितेन्द्रियः, युक्तयुज्यते योगी समलोष्टाश्मकाञ्चनः। शूरोमित्रायुदासीन मध्यस्थद्वेषवर्तिषु, साधुष्वपिचाभावेषु समबुद्धिर्विशिष्यते। योगी युञ्जीत सततम् आत्मानं रहसि स्थितः, एकाकी यदचित्तात्मा निराशीर परिग्रहः। सुसौदेशे प्रतिष्ठाप्य स्थिरमासनमात्मनः, नात्युच्छ्रितं नादिनीशं शैलाजिनं कुशोत्तरं। तत्रैकाग्रं मनः कृत्वा यदसिद्धेन्द्रियक्रियः, उपविश्यासने युज्यात् योगमात्मविशुद्धये। समं कायस्योग्रीवं धारयन् अचलं स्थिरः, सम्प्रेक्ष्य नासिकाग्रं स्वं दिशसारवलोकयन्। प्रशान्तात्मा विगतभिः ब्रह्मचारी व्रते स्थितः, मनसंयम्यमच्चित्तः युक्त आसीत् मत्परः। युञ्जन्नेव सदात्मानं योगी नियतमानसः, शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति। नात्यस्तनस्तु योगोऽस्ति न चैकान्तमनस्ततः, न चातिस्वप्नशीलस्य जाग्रतो नैव साधुन। युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु, युक्तस्वप्नावबोधस्य योगो भवति दुःखः। यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते, यस्पृहः सर्वकामेभ्यः युक्तयुज्यते तदा। यदा दीपो निवातस्य नेङ्गते सोममास्पदा, योगिनो यदचित्तस्य
बुद्धिग्राह्यमतीन्द्रियं वेति यत्र न शैवायं स्थितः तत्त्वतः यं लब्ध्वा सागरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विशाल्यते तं विद्या रूपसंयोग वियोगं योगसंहितं स निश्चयेन योक्तव्यः योगो निर्विण्णचेतसा सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियमरामं विनियम्य समन्ततः शनैः गोद्याद्रिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो निस्सरति मनः सञ्चलमस्थिरं ततस्ततो नियम्येतत् आत्मन्येव वशं नयेत् प्रशान्तमनसं येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषम् युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मेन प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकमोऽस्थितः सर्वदा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपमेन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मदः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि सञ्चलत्वा स्थितिं स्थिरां सञ्चलं हि मनः कृष्ण प्रमादि बलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असंयतात्मना योगः दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुं वायतः अर्जुन उवाच अयदि श्रद्धयोगेन्द्रः योगाचलितमानसः अप्राप्य योगसंसिद्धिं तां गतिं कृष्ण गच्छति कच्चिन्नो भयविप्रस्तः छिन्नाभ्रमिव नश्यति अप्रदिष्टो महाभागो विमूढो ब्रह्मणपदि एतन्मे संशयं कृष्ण सेतुमर्हस्वशेषतः त्वदन्यसंशयस्यास्य सेता न युपपद्यते श्रीभगवानुवाच पार्थनैवेकनामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कच्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् कुशीन् शाश्वतीं समाः सुशीलां श्रीमतां येते योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यदते च ततो भूयः संसिद्धौ कुरुनन्दन पूर्वाभ्यासेन तेनैव क्रियते यतसोऽधिसः जिज्ञासुरवियोगस्य सप्तब्रह्मादि वर्तते प्रयत्त्वा यतमानस्तु योगी संशुद्धकिल्बिषः अनेकजन्म संसिद्धः ततो याति परां गतिं तपस्विभ्योऽधिको योगी ज्ञानिं योगिमनोदितः कर्मिभ्यश्चाधिको योगी तस्माद् योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना
संवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः। ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यदा ज्ञास्यसि तच्छृणु ज्ञानं तेगं सविज्ञानम् इदं पश्याम्यशेषतः यज्ञाभावेन भूयोऽद्य ज्ञातव्यम् अवशिष्यते मनुष्याणां सहस्रेषु कच्चित् यदति सिद्धये यददामपि सिद्धानां कच्चित् मामेति तत्त्वतः भूमिरापो नलो वायुः ब्रह्मणो बुद्धिरेव च अहङ्कार इमीयं मे भिन्ना प्रकृतिरस्तदा अपरेयमिदस्वर्यां प्रकृतिर्विद्धि मे परां जीवभूता महाबाहो येनं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणि त्वधारय अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशि सूर्ययोः प्रणव सर्ववेदेषु शब्दके पौरुषमिषु पुण्यो गन्धप्रकृत्यां च तेजसास्मि विभावसौ जीवनं सर्वभूतेषु तमस्वास्मि तमस्विषु बीजं मां सर्वभूतानां विद्धि भारत सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं परं बलवतां चाहं कामरागविवर्जितं धर्मावृतो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा राजसास्तामसाश्रये मत्त एवेति तान् विद्धि तत्त्वमहेषु ये मयि त्रिविधे गुणमये भावैः ये वि सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्य परमव्ययम् देवी एषा गुणमयी मम माया दुरव्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः मायया बभृतज्ञाना आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मां जना सुकृतिमोऽर्जुन आतो जिज्ञासुरर्काति ज्ञानी स भरतर्षभ तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स सममप्रियः उदारः सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आश्रितः सहियुक्तात्मा मामेवानुत्तमां गतिम् बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेव सर्वमिति स महात्मा सुदुर्लभः कामैस्तरितैर्हृतज्ञानाः प्रपद्यन्ते न्यदेवताः तं तं नियममास्ताय प्रकृत्या नियता स्वया यो यो यां यां तनुं भक्तः श्रद्धया सिद्धुमिच्छति तस्य तस्यां श्रद्धां तामेव विदधाम्यहम् सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च तदकामान् मयैव विहितान्वितान् अन्तवन्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तः ममव्ययम् अनुत्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययम् वेदाहं समधीतानि वर्तमानानि सार्जुन भविष्याणि च भूतानि मां तु वेद न लक्षण
द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां द्वन्द्वकरं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ताः वदन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यजन्ति ये ब्रह्म तद्विदो कृष्णम् अध्यात्मं कर्म साधिलं साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि समां ते विदुर्युक्तचेतसः। ॐ तत्सत्। श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः। अर्जुनोवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञकथं गोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि निरात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरः विसर्गकर्मसञ्चितः अधिभूतं क्षरो भावः पुरुषश्चादिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृताम्बर अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरम् यत्र याति समद्भावं याति नास्यत्र संशयः यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरम् तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धिः मामे वैश्यस्य संशयः अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं प्राणम् अनुशासितारम् अनोरणीयासमनुस्मरेद्यः सर्वस्य दातारमचिन्त्यरूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं शरन्ति तत्ते पदं सङ्ग्रहेण प्रवश्ये सर्वद्वाराणि संयम्य मनो हृदि निरुध्य च मूर्त्यादायात्मनः प्राणम् आस्थितो योगधारणा ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यप्रयाति त्यजन्तेहं स याति परमां गतिम् अनन्यचेता सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्म भुवनालोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यत् ब्रह्मणो विदुः रात्रिं युगसहस्रान्तं देवो रात्रविदो जनाः अव्यक्ताव्यक्तयः सर्वाः प्रभवत्यगरागमे प्रार्थयागमे प्रणीयन्ते तत्रैवाव्यक्तसंज्ञके बोधग्रामस एवायं भूत्वा भूत्वा प्रणीयते प्रार्थयागमे वसन्पार्थ प्रभवत्यगरागमे परतस्मास्तु भावो यः अव्यक्तो व्यक्ताः सनातनः
यस्य सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षरयुक्तः तमाहो परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषस्य परमार्थ लभ्या लभ्यश्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं पश्यामि भरतर्षभ अग्रे ज्योतिर्गः शुक्लः षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्म ब्रह्मविदो जनाः धूमो रात्रिस्तदा कृष्णः षण्मासा दक्षिणायनं तत्र शान्त्रमसं ज्योतिः योगी प्राप्य निवर्तते शुक्लकृष्णे कलियुगे जगदशाश्वते मते एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः नैके सृति पार्थजानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रतिष्ठम् अन्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति साध्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धधानां पुरुषा धर्मस्यास्य परतव अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्त्मनि मया तदमिदं सर्वं जगदव्यक्तमूर्तिना मत्सानि सर्वभूतानि न चाहं तेष्वस्थितः न च मत्सानि भूतानि पश्यन्ते योगमैश्वरम् भूतपन्न च भूतस्थः महात्मा भूतभावनः यदाकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तदा सर्वाणि भूतानि मत्स्थानि ध्रुवधारय सर्वभूतानि कौन्तेय प्रकृतिर्व्याप्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिस्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृष्णम् अवसम्प्रकृतेर्वसा न समानानि कर्माणि निवर्तन्ते धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु मया दक्षेण प्रकृतिः सूयते सचराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मामूढा मानुषीं तनुमाश्रितम् परं भावमदानन्दः मम भूतमहेश्वरम् मोहासा मोहकर्माणः मोहज्ञानादिचेतसः राजसीमासुरीं चैव प्रकृतिं मोहिनीं स्थिताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसः ज्ञात्वा बोधादिमव्ययम् सततं कीर्तयन्तो मां यदन्तर्शतरतराः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन साप्यन्ये यदन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम् अहं कृतकं यज्ञः स्वदागमगमौषधम् मन्त्रोगमगमेवाद्यम् अहमर्घ्यहमुदम् पितामहस्य जगदः माता धाता
सामर्यजुरेव च कलिभर्ता प्रभो साक्षी निवास शरणं सुहृत् प्रभवप्रलयस्थानं निदानं बीजमव्ययम् तवाम्यहमहं वर्षं निर्गुणामि सुधामि च अमृतं चैव मृत्युं च सदसस्वागमर्जुन त्रैविद्यामां सोमवापूतपापा यज्ञैरिष्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यादिविदेव भोगान् ते तं भुक्त्वा स्वर्गलोकं विशालम् क्षीणे पुण्ये मध्यलोकं विशन्ति एवं त्रैर्धर्ममनुप्रपन्ना गदागदं कामकामा लभन्ते अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् यद्देवता कर्ता यजते श्रद्धयान्विताः ते विमामेव कौन्तेय यजन्यविधिपूर्वकम् अहमि सर्वयज्ञानां भोक्ता स प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनादस्य वन्दिते यान्ति देवता देवा पितॄयान्ति पितृग्रहाः भूतानि यान्ति भूतेज्या यान्ति मर्त्याजिनो विमां पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्तिवदतम् अश्नामि प्रयदात्मनः यत्करोषि यदस्नासि यज्जुहोषि तदासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोहं सर्वभूतेषु न मे द्वेष्योऽसि न प्रियः ये भजन्ति तु मां भक्त्या मयि तेषु साप्यहम् अभिजेषु दुराचारः भजते मामनन्यपा साधुरे